त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ नमस्ते रुद्रावनयावतोता ईश्वरे नमः बाहुभ्यां तदे नमः। ॐ याते रुद्रा शिवा तनुर्घोरा पापकासिनी तयानस्तन्नासन्तमय कृषन्ताभिचाक्षी यावसं कृषन्तमस्ते विव्रस्तवे। ॐ शिवां गिरित्रं तां कुरुं माहिषं पुरुषं जगतता। ॐ शिवेन वस्वातां गिरिच्छासावदामसि यथा न सर्वसुमना असता। ॐ अद्य वोचदधिवक्ता प्रथमो देव्यो विसका। ॐ अहिंस सर्वाभ्य सर्वाश धातु धन्यरुद्राचि पराशुवा असो यस्ताम्रो अरुणो युद्धो बभूरु समग्रह ओये रुद्रावितो दिक्षु श्रीता स्वस्तो श्रेष्ठा हेडि निर्मय असोया योस्पति नीलग्रीयो विलोहिता उदयन गोपा वत्सन्नदार्य। ॐ श्री विष्णुर्यातिन नमोऽस्तु निर्ग्रीवाय सहस्राक्षाय मेडुषे अथो ये अस्य सत्त्वानो अहं तेभ्यो करं नमः। ॐ श्री अथो ये सत्त्वानो अहं तेभ्यो करं नमः। ॐ प्रमुच्य धन वनस्त्यो भयोद्योज्यां यास्ते हस्ता ईश्वा पराता भगो वपा विजयं धनु कवर्दिनो विशल्यो बाणवाम् उत अनिसन्नस्य ईश्वा आवरस्य निसद्धि। ॐ याते एतर्विष्टुटम। ॐ श्री हस्ते ओते धनु तया अस्मान् विष्णुक्षमा परिभुजा परिते धन्वनो एतिरस्मान् विरक्तो विश्वता अथो यस्त्वारे स्मन्नीडे इतमा अवत्या धनुष्ट्वा सहस्राक्षसति सुदे। ॐ निरस्या शल्यानां मुखा शिवनो न सुम्ना भव नमस्त आयुत्रायत्राय विष्णवे। ॐ वाभ्यां तते नमो बाहुभ्यां तव धन्वने मानव महान्तमुत्तम मानव अर्वकं माना उचितं मानव मधिवीत्रं मूत्रं मात्रं माना प्रियस्तन्नो रुद्राविसा मानवस्तके तनये मानसे आयुषि घोषु मानो अश्वेषुरिषा मानो विरा रुद्रा भामिनो वदि परविश्वतस्वत्सत्वित्तमा भवामहे नमः। ॐ द्यौ शान्ति अंतरिक्षा शान्ति पृथ्वी शान्तिरापा शान्तिरोगदया शान्ति वनस्पतया शान्ति शान्ति विश्वदेवा शान्ति सामा शान्तिरेधि शान्ति। ॐ शान्तिः शान्तिः शान्तिः।